हिरण्यगर्भ भयिचेतः येनद्योरुग्रा पृथिवी च दृढायेन स्वस्तभितं येन नाकाः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा आविधेम यं क्रन्दसि अवसातस्तभाने अभ्रीक्षेताम् मनसा रेजमाने यत्राभिसूरपुदीतो विभाति कस्मै देवाय हविषा आविधेम आपो हयद्बृहतीर्विश्वमायम् गर्भम् दधानाजनयन्तीरग्निम् ततो देवानाग्ने समवत्तता सुरेकः कस्मै देवाय हविषा आविधेम यस्विदापो महिमा पर्यपश्यद्दक्षम् दधानाजनयन्तीर्यज्ञम् यो देवेष्वधि देवये कासीयत् कस्मै देवाय हविषा आविधेम मानो अहिग्रसेऽर्जनिताय पृथिव्यायो वादिवज्ञ सत्यधम् वाजान यश्चावश्चन्द्रा बृहतीयद्युजान कस्मै देवाय हविषा आविधेम प्रजापते लत्वदेतान्यो विश्वा जातानि परिताबभूव यत्कामास्ते जुहुमस्तन्नो अस्तु भजज्ञस्यामपतयोरयीणाम् अग्न आयोग्रशिपवसासुवोच्चमिषम् च नः आरे बाधस्वदुच्छृणाम् अग्ने पवस्व स्वपाः अस्मे वत्सस्ववीर्यम् तद्भद्रयिम् मयि कोशम् अग्निर्विषिप्पवमानत्वाञ्चयन्यः पुरोहितः तमीमहे महागयम् अभित्वा सूरणो नमो दुग्धायिव धेनवाः ईशा नमस्य जगदस्वद्विषमीशा नमिन्दतस्तुषाः न त्वा वाम् अन्यो दिव्यो न पार्थिवो न जातो न जनिष्यते अश्वायन्तो मघवन्यन्द्रवाजिनो गव्यन्तस्त्वा हवामहे त्वामिद्धि हवामहे सातो वाजस्य कारवाः त्वाम् वृत्रेष्मिन् रसत्पतिम् नरस्त्वाम् काष्ठा सर्वतः सत्पन्नश्चित्रमज्रहस्तधिष्णुयामहस्त वामो अग्रिवः गावस्वग्रक्षामिन्द्रसङ्गीरसत्रावाजन्नजिज्ञुषे कया नश्चित्र आभूवदूती सदा वृधः सखा कया सतिष्ठया वृता कस्त्वा सत्यो मदा नाम् मग्नेष्ठो मत्सदन्धसः गृहाति दारुजेवसु अभीषु नः सखी नाम पिता चरित्रेणाम् सतम्भवास्यूतये यज्ञायिज्ञावो अग्नये गिरा गीरा च दक्षसे प्रवयममृतम् जातवेदसम् प्रियम् मित्रम् न सज्ञेशिषम् ओज्जो न पातज्ञे सहितायमस्मयुद्दासे एव हव्यदातये भुवत्पादे अश्वपिता भुवत्कृत उतत्राता तनूनाम् संवत्सरोऽसि परिवत्सरोऽसीरावत्सरोऽसीद्वत्सरोऽसि वत्सरोऽसि उषसस्ते कल्पन्तामहोरात्रास्ते कल्पन्तामघ्रमासास्ते कल्पन्ताम् मासास्ते कल्पन्तामवस्ते कल्पन्ताज्ञसंवत्सरस्ते कल्पताम् प्रेत्याये सञ्चान् च प्रचसारया सुपर्णचिदासितया देवतयाङ्गिरस्वध्रुवस्यीला ओम् इति एकोनत्रिंशोऽध्यायः
अथ त्रिंशोऽध्यायः ॐ होता आयक्षत् समिधेन्द्रमिलस्पदेनाभा आ पृथिव्या अधि दिवो वष्मनं समिध्यतवो जिष्ठश्चर्षणीसहां वेत्वाज्यस्य होतर्विज होता आयक्षत्तनूनपा आतमोदिहृज्येतारवपरादितम् इन्द्रम् देवग्रः सर्विदम् पतिभिर्मधुमत्तमय्यम् नरासज्ञसे न तेजसा वेत्वाज्यस्य होतर्यजा होता आयक्षतिरा आभिरिन्द्रमीलितमाजुह्वा आनमवत्यम् देवो देवैः सवीर्यो वज्रहस्तः पुरन्दरो वेत्वाज्यस्य होतर्यजा होता आयक्षद्वर्हिषीन्द्रम् निषद्वरम् रेषभन्नव्यापसम् वसुभिरुद्रैरादित्यैस्तयुद्भिर्बर्हिरासदद्वेत्वाज्यस्य होतर्यजा होता आयक्षदो यो न वीर्यज्ञसहोद्वारयिन्द्रमवर्धयन् सुप्रायणा अस्मिन् यज्ञे विश्रायं तावता वृधोद्वारयिन्द्राय मेधुषेव्यं त्वाज्यस्य होतर्यजा होता आयक्षदुषे इन्द्रस्य धेनो सुदुभे मातरा मही सवातरौ न तेजसा वत्समिन्द्रमवद्धताम् भीतामाज्यस्य होतर्यजा होता आयक्षद्वेयम् व्याहोता आराभिषजा सखा आया हविषेन्द्रम् विषज्यतः कवीदेवौ प्रचेतसायुञ्जाय दत्त इन्द्रियम् भीतामाज्यस्य होतर्यजा होता आयक्षद्विश्रो देवीयन्नभेषजन्त्रयः त्रिधाता गोपसयिला सरस्वती भारतीमहीः इन्द्रावत्नेर्हविष्मातीर्यन्त्वाज्यस्य होतर्यजा होता आयक्षत्तष्टारमिन्द्रम् देवम् विषयज्ञे सुयजम् घृतश्रियम् पुरुरूपज्ञे सुरेतासम् मघोरमिन्द्रायत्त्वष्टादिन्द्रियाणि वेत्त्वाज्यस्य होतर्यजा होता आयक्षद्वनस्पतिज्ञे शमितारज्ञे शतक्रातुम् धियो ज्योष्टारमिन्द्रियम् मध्वा आसमन्द्यम् पतिभिः सुरेभिः स्वदापि यज्ञम् मधुगाघृतेन वेत्त्वाज्यस्य होतर्यजा होता आयक्षदिन्द्रग्रस्वाहाज्यस्य स्वाहा मेदसस्वाहा अस्तोकानाग्रस्वाहा स्वाहाकृतीनाग्रस्वाहा आहव्यसो उत्पीनाम् स्वाहा देवाहाज्यवाजुषाणा इन्द्राज्यस्य व्यम् तु होतर्यजा देवं बलिरिन्द्रज्ञेषु देवं देवैर्वीरमस्तीयन्नं वेद्यामवर्धयत् मस्तो अर्भृतं प्राप्तोऽर्भृतज्ञे राजा बर्हिष्मतोऽत्यागाद्वसुवने वसुधेयस्य वेतु यजा देवीयद्वारयिन्द्रज्ञे सम्भ्राते वीरग्र्यामन्दवर्धयन् आवत्सेन तरुणेन कुमारेण च वीवतामार्वाणज्ञरेणुकाकाडम् नुदन्ताम् वसुवने वसुधेयस्य व्यम् त्रियजा देवी उषासानक्तेन्द्रै यज्ञे प्रायत्यह्वेताम् दैवीयर्विसप्राया सृष्टाज्ञे सुप्रीते सुधीते वसुवने वसुधेयस्य वीताञ्जजा देवी योष्ट्रीवसुधिति देवमिन्द्रमवद्धता अयाव्यन्याघाद्वेषाग्रस्याम्यावक्षद्वसुवार्या निजचापानाय शिक्षिते वासुवने वसुदेकस्तवीताञ्च देवी पूर्वजाहूति दुघे सुदुघे पयसेन्द्रमवर्धताम्
शमोर्जा मन्या वक्षत्सग्धिग्ने सपीति मन्या नवेन पूर्वं दयामाने पुराने नवमधामोर्जा मोर्जाहुति मोर्जयामाने वसुवार्या नियजमानाय शिक्षिते वासुवने वसुधेयस्य वीताञ्जजा देवानीं व्याहोतारा देवमिन्द्रमवर्धताम् हराजाष्टाम् वसुवार्या नियजमानाय शिक्षितौ वासुवने वसुधेयस्य वीताञ्जजा देवी अस्तिस्रस्तिस्र देवी पतिमिन्द्रमवर्धयन् अस्त्रक्षभ्रादेदिवज्ञरुद्रैर्यज्ञसरस्वतीलावसुमती गृहाद्वासुवने वसुधेयस्यौयन्तु यजा देवयं गोनदासज्ञसस्त्रिवरूतस्त्रीबन्धुरो देवमिन्द्रमवर्धयत् शतेनाशितिपृष्ठानामाहितः सहस्रेण प्रवर्तते मित्रावरुणेदस्य होत्रमर्हतो बृहस्पतिस्तोत्रमश्विनाभ्यर्यवं वसुवनेः वसुधेयस्य वेतुयजा देवो देवैरर्वनस्त्वचर्हिरण्यपन्नो मधुशाखस्व पिप्पलो देवमिन्द्रामवर्धयत् दिवमग्रेणास्त्रैक्षतान् परिक्षम् पृथिवीमा विज्ञेहेऽप्यसुवने वसुधेयश्च वेतुयजा देवम् बर्हिर्वारीवीराम् देवमिन्द्रमवर्धयत् स्वासस्थमिन्द्रेणासन्नमन्या बर्हिर्गश्यभ्याभूवद्वसुवने वसुधेयश्च वेतुयजा देवो अग्निस्विष्टकृद्देवमिन्द्रमवर्धयत् स्विष्टम् कुर्वन् स्विष्टकृत्स्विष्टमद्यकारोतु न वसुवने वसुधेयस्य वेतु यजा अग्निमद्यहोदाहारमवृणीतायै यजमानः पचम् त्वक्तीर्पचम् पुरोलासम् बध्नम् इन्द्रायच्छाकम् सूपस्थाद्य देवो वनस्पतिरभवदिन्द्रायच्छायेन अधत्तम् मे दस्त प्रतीपचताभिर्भीतवेव धरपुरोणाशेन त्वामद्यलेशे होतायक्षत्समिधानम् महद्य सस्सुसामिद्धम् वरे अञ्जमग्निन्द्रम् वयोधसम् गायत्रीयम् छन्दायम् दियम् त्र्यभिङ्गाम् वयोदधत्वे त्वाज्यस्य होतर्यजा होतायक्षत्तनूनपातमुद्धितञ गद्भमवीगद्रथे शुचिमिन्द्रम् वयोधसम् उष्णिरम् छन्दायम् दियम् विद्यवाङ्गाम् वयोदधत्वे त्वाज्यस्य होतर्यजा होतायक्षदीरेण्यमीलितम् वृत्तहन्तामिलाभिरेव्यज्ञसहस्रोममिन्द्रम् वयोधसम् अनुष्टुभञ्चन्द्रायन्द्रियम् पञ्चाविङ्गाम् वयोदधत्वे त्वाज्यस्य होतर्यजा होतायक्षत्सु बर्हिषम् पूषन्वन्तममत्यग्नेशीलम् तम् बर्हिषि प्रिये मृतेन्द्रम् वयोधसम् प्रकृतीयम् छन्दायन्द्रियम् त्रिवत्सङ्गाम् वयोदधत्वे त्वाज्यस्य होतर्यजा होतायक्षद्विजस्वतेस्सु प्रायणारे तावृधो द्वारो देवीयर्हिरञ्जयेयब्रह्माणमिन्द्रम् वयोदसम् पङ्क्तिम् छन्दायिहेन्द्रियम् तुर्यवाङ्गाम् वयोदधद्यम् त्वाज्यस्य होतर्यजा होदायक्षत्सुपेशासासु शिल्पे बृहती उभे नक्तोषासा नदर्शते विश्वमिन्द्रम् वयोधसम् विष्णुवञ्चन्द्राङ्गेम् वृजम् वष्ठवाङ्गाम् वयोदधद्वीतामाद्यस्य होतर्यजा होतायक्षत्रुचेतसा देवानामुत्तमै यशो होतारादीयुव्या कवीशयुजेन्द्रम् वयोधसम्
जगतीं छन्दायं क्रियमाणद्वाहङ्गां वयो ददद्वीतामाज्यस्य होतर्यजा होता आयक्षप्ये सस्वतीस्तिश्रो देवीयर्भिरङ्गयेऽभारतीय बृहतीयं महेऽपतिमिन्द्रं वयोधसम् विराजं छन्दायिहेन्द्रियं धेनुङ्गान्नवयो दधत्यं वाज्यस्य होतर्यजा होता यक्षत्सुरेता सन्तुष्टाहारं पुष्टिवर्धानज्ञे रूपाणि विभ्रातं पृथक् पुष्टिमिन्द्रं वयोधसम् द्विपदं छन्दायिन्द्रियमुक्षाणङ्गान्नवयो दधत्वे त्वाज्यस्य होतर्यजा होरायक्षध्वनस्पतिज्ञे समितारज्ञे शतक्रातुज्ञे हिरण्यपन्नमुक्तिनज्ञे रसमाभ्रातं वसिं भगमिन्द्रं वयोधसम् रघुभं छन्दायिहेन्द्रियं वसां देहकङ्गां वयो दधद्वे त्वाज्यस्य होतर्यजा होता आयक्ष स्वाहाकृतिरग्निं गृहपातिं पृथग्वरुणं भेषजं कविं क्षत्रमिन्द्रं वयोधसम् अतिच्छन्दसं छन्दायिन्द्रियं मृगदेशभङ्गां वयो दधद्व्यं त्वाज्यस्य होतर्यजा देवं बलिहिर्वायोधसं देवमिन्द्रामवर्धयते गायत्र्याच्छन्दसेन्द्रियं चक्षुरिन्द्रे वयोदधद्वसुवने वसुधेयस्य वेतु यजा देवी अद्वारो वयोधसर्गे शुचिमिन्द्रामवर्धयन् उष्णिहाच्छन्दसेन्द्रियं प्राणमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वियन्तु यजा देवी उषासानक्ता देवमिन्द्रं वयोधसं देवी देवमावर्धता अनुष्टुभाच्छन्दसेन्द्रियं बलमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वीताय च देवी योऽष्ट्रीवसुधिति देवमिन्द्रं वयोधसं देवी देवमावर्धता बृहत्याच्छन्दसेन्द्रियग्श्रोत्रमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वीताय च देवी भूवर्जाहूती दुघे सुजुघे पयसेन्द्रं वयोदसं देवी देवमावर्धता पङ्क्याच्छन्दसेन्द्रियज्ञे शुक्रमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वीताय च देवादीं व्याहोदादेवमिन्द्रं वयोधसं देवौ देवमावर्धताम् पृष्टुभाच्छन्दसेन्द्रियं कृषिमिन्द्रे वयोदधद्वसुवने वसुदेवस्य वीताय च देवी अस्तिश्वस्तिश्रो देवी अर्वयोधसंपतिमिन्द्रमवर्धयन् जगत्याच्छन्दसेन्द्रियज्ञोषमिन्द्रे वयोदधद्वसुवने वसुदेवश्चव्यं तु यजा देवो नरासज्ञेशो देवमिन्द्रं वयोधसं देवो देवमावर्धयत् दिवाच्छन्दसेन्द्रियं रूपमिन्द्रे वयोदधद्वसुवने वसुदेवस्तवे तु यजा देवो वनस्पतिर्देवमिन्द्रं वयोधसं देवो देवमावर्धयत् विपराच्छन्दसेन्द्रियं भगमिन्द्रे वयोदधद्वसुवने वसुधेयश्च वेतुयच देवं बलिहिर्वारीतीनां देवमिन्द्रं वयोधसं देवं देवमावर्धयत् कतुभाच्छन्दसेन्द्रियं यशयं देवयोदधद्वसुवने वसुधेयश्च वेतुयच देवो अग्निसृष्टकद्देवमिन्द्रं वयोधसं देवो देवमावर्धयत् अतिच्छन्दसाच्छन्दसेन्द्रियं क्षत्रमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वेतुयच अग्निमद्यहोदारमवृणीतानि यजमानः पचन् भक्तिर्पचन् पुरोलासं बध्नन्निन्द्राय वयोधसेच्छानम् सोपस्था अद्य देवो वनस्पतिरभवन्द्राय वयोधसेच्छागेन
अधत्तम् मे रक्त प्रतिपचताभिर्भेदवी मृधत पुरोणाशेन त्वामद्यर्षे ॐ इति त्रिंशोऽध्यायः अथ एकत्रिंशोऽध्यायः ॐ समिद्धो अञ्जन् कृतरं मतीनां घृतमग्ने मधो मत्पिन्दमानः वाजीवान् वाजिनं जातवेदो देवानां मक्षिप्रियमासतस्थम् घृतेनाञ्जन् सम्पथो देवजानां प्रजानं वाज्यव्येतु देवान् अनत्वा सप्ते प्रदिशश्चन्ताग्रस्तधामस्मै यजमानाय धेहि ईयद्यस्यासि मन्दश्च वाजिन्नाशुश्चासि मेऽभ्यश्च सप्ते अग्निष्ट्वा देवैर्वसोभिः सजोषाः प्रीतम् वह्निम् वहतु जातवेदाः स्थीरम् बर्हिः सुष्टरी माजुषानोरुपृथुप्रथमानम् पृथिव्याम् देवेभिर्युक्तमदीतिः सजोषास्योनम् गृह्वानासो विते दधातु एतावूपस्सुभगा विश्वलोपाविपक्षोऽभिश्रयमाणावृदातैः विश्वाः सतीः कवशः सुम्भमानाद्वारो देवीः सुप्रायणा भवन्तु अन्तरा मित्रावरो नाचरन्ति मुखम् यज्ञानामभिसंविधाने उषासा वाग्येषु हिरण्येषु शिल्पे ऋतस्य योना इह साधयामि प्रथमा वाग्येषरथिना सुवर्णा देवो पश्यन्तौ भुवनानि विश्वा अभिप्रयम् चोदना वाङ्मिमाना होता राज्योतिप्रदिशा दिशन्ता आदित्ययन्नो भारतीवष्टु यज्ञज्ञे सरस्वती सह रुद्रेयन्न आवीत् इडोपाहूता वसुभिः सजोषा यज्ञम् नो देवीरमृतेषु धत्ता त्वष्टा वीरम् देवका मञ्जजानत्वष्टुरर्वा जायत आशुरस्वाः त्वष्टेदम् विश्वम् भुवानन्दजानबहो कर्तारमिह यक्षिहोतः अश्वाभृतेनत्मन् व्यासमत्त उप देवाेतु सप्राथयेतु मनस्पतिर्देवलोकम् प्रजानम् नग्निना हव्यास्वादितानि वक्षत् प्रजापतेऽस्तपसा वावृधानः सद्यो जातो दधिषे यज्ञमग्ने साहा कृतेन हविषा पुरोगायाहि साध्या हविरदन्तु देवाः केतुम् गृह्णन्न केतवेपेशो मल्या अपेशसे समुषद्धीरजा यथाः जीवो तस्यैव भवति प्रतीकम् यद्वन्मीयापि समदामुपस्थे अना विद्यया तन्वादयत्वज्ञेरुत्वा ब्रह्मा नो महिमापि वक्तु धन्वा नागाधन्वा नाजुञ्जाये मदन्वा नाजीयव्राः समदो जयेम धनुस्वत्वारवकामम् क्रीणोति धन्वा नासर्वाः प्रदिशो जयेम ते आचरन्ति समाने वयोषा माते वा पुत्रम् विभृतामुपस्थे अपशत्रोऽहम् विध्यताज्ञसंविधाने आत्मीः इमे विष्फुरन्ति अमित्रान् वक्षम् वीरेदागानीगन्ति कर्णम् प्रियज्ञे सखायम् परिशस्त जाना योषे वशिम् ते वितताभिनन्दम् चारिजज्ञे समाने पारयन्ति अहीरिव भोगयपर्येति बाहुञ्जाया हेतिम् परिबाधमानः
hastagno visva vajuna ani vidvam puham puhagve sampari pata visvataha vahmedam pita bahurasya puttrasticca peno disamana bhagatya yishudhissankaprutanascha sarva akprishte ninabhrodayati prasuta subannam vaste mrigo asyadam togo vissamnaddha patati prasuta yatrana rasanta vishadravam pitatrasmabhyamisha vasharma yagnesan vanaspate vihaddam gohi bhuja asmatsaka pratarana suviraha gohissamnaddho asivila yashvastata te jayatuje pahali tathe tikthan dayati vajita puro yatra yatra kamaja te susharathihi amishu nam mahimanam panayatamana paschadano yajjanti rasmayaha ayam khyandisam vesham jagana upajignate asvajani prachetasosvam samatsu chodaya upasvasaya prithive mutadhyam purutrate manutam vitti tanjagat sadam dubhe sajurimrena devai abdhuradhaniyo apase dhasatrun yadakram daprathaman jajamana bhujyam samudradhita bhapurishat shenasya vakshaharinasya bahu upastutyam mahi jatam te arvan yamena dattam pratayena mayuna indrayenam prathamo adhyatishthat gandharvo asya rasana mayunabhyapsu radashvam vasavo niratashta asiyamo asya adityo arvandasi prito guhyenam ratena asisomena samaya vipritta ahuste apreni divibandhanani Trinita avrtti vibandhana nitrem yatsutrem yamtasya budre uteva mevarunaschan sarvanyatra ata ahupparamancha nitram imadeva jinnavamarjana nima safana agnyasa yatam yathanaha atrāte bhagyāra sanāha pasya mṛtasya yāha virakṣanti gopāha ātmānam te manā sārādha jāna mavo divā patayam pampatangam siro apasyam patibhissuge vīranena vṛjyeha vānam pakatrī atrāte rūpamuttamamā pasyam jigīśamāna viṣāpadevoh yadāte vartto anubhogamānaḍā nityadiṣṭhavoṣa dhīra-jīgah anudvārato anumaryo arvannanugāvo nubhagah kanīnāṁ anuvrātā sastavā sakhyamī yuranu devā bāmile vīrjam te hiranyasungoyo asya padamano java avarayindra asit devayudasya virajyama janyo arvantam prathamo adhyatishthat iyammanta asasyika madhyama sasagne suranaso divyaso atyaha अग्नेसायी वश्रे निशोयादं तेयताक्षीषद्दिव्यमज्ञमश्वाः तव शरीरं पतयष्पर्वन्तव चित्तं वातायि बद्धजीवान् तव शृङ्गा निविष्ठिता पुरुत्रारण्येषु च भूराणाचरन्ति उपप्रागाच्छसानं वाब्जं वा देवद्री चामनसा दीर्ज्यानः अजः पुरोणीयतेनाभिरस्यानुपश्चात्कमयो यन्ति देभाः उपप्रागात्परमं यत्सदस्तमर्वाम् अच्छा पितरं मातरं च
अद्यादेवान्युष्टातमो हि गम्या अथा सा अस्ते दाशुषेवाद्यानि समिद्धो अद्यमनुषो दुरोणे देवो देवान्यजसि जातवेदः आचवः मित्रमहश्चि कित्वाम् पन्दूतः कविरासि प्रचेताः तनोनपात्प्रसरितस्य जानाम् मद्वा समङ्गम् स्वादया शुचिह्वा मन्वान्निधिभिरुतयज्ञवृन्दम् देवत्रा च कृणुह्यध्वरम् नाः न दासज्ञासस्य महिमानामेषामुपस्तोषामयगतस्याजग्नीः ये शुक्रदावत्सु च योगिजन्धास्तन्ति देवा उपजानिहम्जाम् आचरित्वा आनयीर्ज्योवन्द्यश्चायाह्यग्ने वसुभिः सजोषाः त्वम् देवानामसि यः पहो दासयेनान्यक्षीषितो यजीयान् प्राचीनम् बर्हि प्रदिशा पृथिव्यावस्तोरस्यावृज्यते अग्रे अह्मा यः प्रथते वितरम् वरीयो देवेभ्यो अदीतये स्योलम् वचस्पतेवम् विया विश्वायम् ताम् पतिभ्यो न जनाय शुम्भमानाः देवीरद्वारो बृहतेऽविश्वमिन्द्रा देवेभ्यो भवद सुप्रायणाः आश्वयन्ति यजते उपाके उषा सा दत्ता सततान् नियो नौ दिव्ये योषाणे बृहति सुरुक्मे अधिश्रियज्ञे शुक्रविशम् दधाने देव्याहोतारा प्रथमा सुवाचाभिमा आना यज्ञम् मनोषो यजद्धि प्रचोदयन्तादिकथेषु कारो प्राचीनम् ज्योतिप्रदिशा दिशन्ता आनो यज्ञम् वरतीतूय मेऽप्युलामनुष्वदिह चेतयम् तिस्रो देवेऽप्रभिरेरज्ञस्यो रज्ञसरस्वती स्ववासस्सदन्तु यैवेद्यावा पृथिवीजनित्रीरूपैरपि ज्ञाशब्दुवानानि विश्वा तमद्यहो दर्शितो यजीयान् देवम् प्रष्टारमिह यक्षिविद्वान् उपावासि चत्मम् यासमञ्जम् देवानाम् पाधारुधा हवीग्नशि वनस्पतिः समिता देव अग्निस्वदम् तु हव्यम् मधुना धृतेन सद्यो जातो अव्याविमीतयज्ञमग्निर्देवानामभवत् पुरोगाः अस्य होतप्रतिश्रुतस्य वाचि स्वाहा कृतज्ञहविरादन्तु देवाः अग्नये गायत्राय त्रिवृते राथम् बलायाष्टाकापालयिन्द्राय त्रयष्टोभाय पञ्चदशाय पार्हतालीकादशकपालो विश्वेभ्यो देवेभ्यो जागातेभ्यः सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानुष्टुवाभ्यामेकविघ्नेशाभ्याम् वै राजाभ्याम् त्वयस्या बृहस्पता ये पाङ्काय तृणवाय शाक्वराय चरुस्सावित्र औष्णीहाय त्रयस्त्रिग्नेशाय रैवताय द्वादशकपालप्राजापत्यश्चरुरदित्यै विष्णोपत्यै चरुरग्नये वैश्वानराय द्वादशकपालो नोमत्या अष्टाकपालः आग्नेय कृष्णग्रीवस्तारस्वती मेषी बभ्रुः सौङ्गः पौष्णस्यामस्येति पृष्ठो वार्हस्पत्यः शिल्पो वैश्वदेवः ऐन्द्रोमा आदृतः कल्माष ऐन्द्राग्नः सज्ञहीतोरामस्सावित्रो वा आदृणः कृष्णलेकाशि पात्रे त्वाः अग्नयेनी कवते रोहीताञ्जिरलद्वानधोरा आमौ सावित्रौ पौष्णौ रजतनाभीवैश्वदेवौ विषङ्गौ तु परौ
मारुतः कल्माषा आग्नेयः कृष्णोजस्रारस्वती मे शिवा अरुणः ते स्वाहा ॐ इति एकत्रिंशोऽध्यायः अथ द्वात्रिंशोऽध्यायः ॐ अस्याजरा आसो दमा मरित्रा अत्रद्धो मासो अग्नयः पापकाः स्वात्रासो अभुरण्यवो अवनर्षदो वायवो न सोमाः हरायो धूमकेतवो वातजूतामुपद्यवी यतम् देवृथाग्नयाः यजा आनो मित्रावरुणा यजा देवा कृतम् बृहत् अग्नेयक्षस्वन्दमम् युक्षाहिले बहूता वाव अश्वाग्नेरथीरीव निहोता पूर्यस्तादः देविरूपेतरस्वर्थे अन्यान्या वत्समुपधापयेते हरिरन्यस्यां भवति स्वधावां शुक्र अन्यस्यां ददृशे सुमच्चाः अयलिह प्रथमोदायुधातभृहोता युधिष्ठो अध्वरेष्वीर्याः यमप्ना वा नो मृगावो विरुचुर्वनेषु चित्रम् विभ्रम् विशेवीशे त्रीणि शतात्रिसहस्राम् यज्ञम् विघ्नेशश्च देवानपाचासपर्यम् अवोक्षम् घृतैरस्त्रेणम् बलिरस्मा आदिभ्रोता आरण्यासादयन्ता मूर्धानम् दिवो आरतिम् पृथिव्यावेश्वानरमृत आजातपत्निम् कविज्ञसम्राजमति सिञ्चनानामासन्मापात्रम् जनयन्त देवाः अग्न्यम् वृत्राणि जङ्घनव्यविणस्वे पण्ययाः समिद्धः शुक्र आहूतः विश्वे सोम्यम् मद्वग्नयन्द्रेण वायुना पिबा मित्रस्य कामाभिः आयदिषे नृपतिम् ते च आनक्षुचिरेतो निषिक्तम् दौरधीके अग्निस्तर्धमनवद्यैवानग्निस्वाद्यम् जनयत्सूदयच्च अग्ने सद्धामहते सौभागायतमद्भिन्नाम् युक्तमानि सन्तु सञ्जास्त्वत्यग्ने सुजममात्रेणश्वशत्रो यतामपि जुष्ठामः अग्नेऽसि त्वाग्नेहि मन्द्रतामर्कशोकैर्वावृमहेमहे न श्रोष्यग्ने इम् ब्रह्मत्वासवासा देवता आवायुम् वृणम् त्रिराधा साहृतमाः ते अग्ने स्वाहुतप्रियासस्सन्तु सूरयाः यन्ता रोजे मघवा नो जनानामूर्वान्दयम् तगोदाम् ज्योतिष्वत्कर्णवर्णे भग्देवैरग्ने सजावाभिः आसीदम् तु बर्हिषि मित्रो अन्यमाप्रातर्या वा नो अध्वरम् विश्वेषामदीतम् यज्ञियानाम् विश्वेषामदीतर्मानुषाणाम् अग्निर्देवा नाम वा आवृणानः सुमृळीको भावतु जातवेदाः महो अग्नेः सविदानस्य सर्वञ्जनागामित्रे मरु मे स्वस्तये ज्येष्ठे अस्यामसवितुः सवीमनि तद्देवा नाम वो अब्जावृणीमहे आपश्चित्युस्तर्यो न गावो नक्षम् मृतञ्जरितारश्चयन्द्र या हि वायुर्मदियुतो नो अच्छाप्तग्नहि देवद्रया सेविवाजान् ग्राम उपामतावतम् महीयज्ञस्य रक्षुदा उभागम् नाहि रञ्जया
यदद्यशूरबुधितेनागामित्रो अर्यमा सुवापि सविता भगाः आसुते सञ्चतस्रिषग्नरोदस्योरभिश्रियम् असादधीतवृषभम् तम् प्रत्मखायम् वेनश्चोदयते आतिष्ठम् तम् परिविश्वे अभूषम् श्रियोपसालश्चरति स्वरोचिः महत्तद्विष्णो असूरस्य नामा विश्वरूपो अमृतालिरस्थौ प्रवो महेमन्दमानायाम् वसोच्चा विश्वानाराय विश्वाभुवे इन्द्रस्य यस्य सुमाषग्ने स होमहिष्यवो बृह्णम् च रोदसीसपर्यताः बृहन्नि विद्मये शाम्भूरीसत्तम् पृथुस्वरूः येषामिन्द्रो युवासखा इन्द्रे हि मत्सन्दासो विश्वे विश्वमपर्वाभिः महाभिष्टिरोजसा इन्द्रो वृत्रमावृणाच्छब्दानीति प्रमायिना ममिना वत्पानीतिः अहम् यज्ञसमुषधध्वनेष्वाविद्धेना अकृणोद्राम्यानाम् कुतस्तमिन्द्रमाहीनः सन्नेको यासि सत्पते किन्ता युत्था सम्पृच्छसे समरालस्तु भानेयम् गोचेस्तन्नो हरिगोयत्ते अस्मे महाइन्द्रो यवोचसा कदाचनस्तरीरासि कदाचन प्रयुच्छसि आतत्तायुम्राय वक्वनम् ताभियभूवर्वम् गोमम् तम् पितृक्साले तकत्संये पूर्वपुत्राम् महीर्मे सहस्राधाराम् बृहतीम् दुदक्षम् इमाम् तेऽधिजम् प्रभारे महो महीमस्य स्तोत्रेऽधिषनायत्ता आनये तमुत्सवे च प्रसवे च सा सहिन्द्रम् देवासस्तवासामधन्नम्बृहद्देवतु सोम्यम् मद्वा यद्वदद्यज्ञवाता अविःकृतम् वाता ज्योतो यो आभिरक्षातित्मना अप्रजा पूवोषमृदा विराजति उदुत्तम् जातवेदसम् देवम् वहन्ति केतवाः दिशे विश्वायसूर्यम् येनापावकचक्षसा भुरण्यम् भञ्जनाम् अनु त्वम् वारुणपश्यसि देयम् या अध्वर्यो आगतज्ञरथेन सूर्यत्वच मध्वा यज्ञसमम् जाते तम् रत्नधायम् वेदश्चोदयच्चित्रम् देवानाम् आनयुलाभिर्विदथेषु स्वस्ति विश्वानारस्वरिता देवयेतु अपि यथा आयुवा नो मत्सता नो विश्वञ्जगदभिपित्वे मानीषा यदद्यगच्चामित्रगम् मृदगाः अभिसूहन्या सर्वम् तदिन्द्रदेवसे तरणर्विश्वदर्शतोज्योतिष्कृदासि सूर्या स्तमाभासिरोचनम् तत्सूर्यस्य देवत्वम् तम् वाहित्वम् मध्यारक्तोद्विताग्रेसञ्जाभार यदेदयुक्तहरितः सदस्तादाद्रात्रीवासत्पन्वेशिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपम् गृणुतेऽप्योरुपस्थे अनन्तमङ्गद्विषादस्तवादकृष्णमङ्गद्भरितस्तम्भारन्ति वन्महा आशिशोर्यबला आदित्यमहा आसि महस्ते सतोमाहिमापानस्य देऽब्धादे एव महा आसि वत्सोऽर्यस्मवासा महा आसि सप्रादे एव महा आसि मह्ना देवानामसूर्यः पुरोहीतो विभुज्यो दलताभ्यम्
सायन्तैव सूर्यम् विश्वे लिम्बस्य भक्षत वसूरिजाते च न मानवो च सा प्रतिभागम् नदीभिव अद्यादेवाहुदीता सूर्यस्य निरग्ः सप्तिवृता निरवद्यात् तन्नो मित्रो वरो नामामहन्तामदेतिसिन्धु पृथिवी उतद्यौः आकृष्णेन रजसामत्तमानो निवेशयम् अमृतम् मत्यम् च हिरण्ययेन सवितारथेन देवो या आदिभुवनानि पश्यन् प्रवाव्रजे सुप्रया वर्यिरे क्षामा विस्पतीव वीरीतय्याते विषामत्तो ऋषसः पूर्वहूतौ वायुः पूषाः स्वस्तये नियुत्वा इन्द्रवायो बृहस्पतिम् मित्राग्निम् पूषणम् भगम् आदित्यान्मारुतम् गणम् वरुणः प्राविता भूवन्मित्रो विश्वाभिरुतिभिः करातान्नसुराधसः अधीन इन्द्रैषाम् विष्णासजात्यानाम् इतामरुतो अश्विना तम् प्रत्नथायम् वेनश्चोदयद्ये देवास आनयुलाभिर्विश्वेभिः सोम्यम् मध्वो मासश्चर्षणी धृतः अग्नयन्द्रवरुणमित्रदेवा श्रद्धप्रयम् तमारुतोत विष्णो उभाना सत्या रुद्रो अधग्ना पूषा भगः सरस्वतीजुषन्ता इन्द्राग्निमित्रावरुणादितिग्रस्व पृथिवीन्द्याम् मरुतः पर्वताव अपः हुवे विष्णुम् भूषणम् ब्रह्मणस्पतिम् भगन्नु सज्ञे सज्ञे सवितारमूतये अस्मे रुद्रा मेघना पर्वतासो वृत्रहत्ये भराहूतौ सजोषाः यस्सज्ञे सतेऽस्तु वते धायी पज्य इन्द्रज्येष्ठा अस्माम् आवन्तु देवाः अर्वाञ्च अद्याभावता यजत्रा आवोहाद्दिभयमानम् व्ययेयम् त्राध्वन्ना देवा निजरो वृकस्य त्राध्वम् कर्तादवपदो यजत्राः विश्वे अद्य मरुतो विश्वभूति विश्वे भवन्तग्नयः समिद्धाः विश्वे नो देवा अवसागमन्तु विश्वामस्तु द्रवीणम् वाजो अस्मि विश्वे देवा शृणुते मग्नहवम् मे ये अन्तरिक्षे यमुपद्य विष्ठा ये अग्निजिह्वा उत वा यजत्रा आसद्यास्मिन्वर्हिषीमादयध्वम् देवेभ्यो हि प्रथमै यज्ञेभ्यो मृतत्वज्ञ सुवसी भागमुत्तमम् आदिद्रामानज्ञ सवितर्व्योऽन्नुषेणु चीना जीवितामानुषेभ्यः प्रवायुमच्छा बृहती मानीषा बृहद्रायिम् विश्ववारज्ञरथप्राम् युतद्यामानियुतः प्रत्यमानः कविः कविमीयक्षसि प्रयज्य इन्द्रवायु इमे सुतावुपप्रयोभिरागतम् इन्द्रवो वा मुसन्तिः मित्रज्ञो वे पूतदक्षम् वरुणम् च ऋषादसम् धियम् घृताचीर्गसाधन्ता दस्रा आयुवाकावस्तुता न सत्या वृत्तवर्हिषः आयातज्ञरुद्रवर्तनी तम् रत्नथायम् वेनश्चोदयत् विदद्यदी सरमारुग्नमद्रेर्महिपातः पूर्व्यज्ञसध्यक्तः
अग्रम् नयत्सुपद्यक्षारानामच्छारवम् प्रथमाजानतीगात् न हि स्वसमवेदन्नन्यमस्माद्वैयस्वानरात्पूरयेतारामग्नेः ये मे एनमवृधन्नमृता अमत्यम् वैयस्वानरम् क्षेत्राजित्याय देवाः उग्रावेघनिना मृधा इन्द्राग्नेः वामहे तानामृळात ईदृशे उपास्मै गायता नरः पवमानायेन्द्रवे अभिदेवा इयक्षते ये त्वाहिहत्ये मघवन्नवर्धन्येषाम् परे हरिवो ये गयुष्टौ ये त्वा नूनमनुमदन्ति विप्राप्पिवेन्द्रसोमग्सगाणामरुद्भिः ज्येष्ठा उग्रः सहसेतुराय मन्द्रवो युष्ठो बहुलाभिमानः अवर्धन्निन्द्रम् मरुतश्चिदत्र माता यद्वीरम् दधनभ्यनिष्ठा आतून इन्द्रवृत्रहन्नस्माकमर्दमागहि महान्महीभिरूतिभिः त्वमिन्द्रप्रतोऽर्तिष्वभिविश्वा असि स्पृधाः असस्तिः च निता विश्वतोरसि त्वन्तोऽर्यतरुष्यतः अनु ते सुष्मन्तुरयम् तमीयतुः क्षोणीषि सुन्नमातराः विश्वा अस्ते स्पृथस्नतयन्तमन्यवे वृत्रञ्यदिन्दतोर्वसी यज्ञो देवानाम् प्रत्येति सुम्नमादित्या सोभवता मृळयन्ताः आभोर्वाची सुमतिर्वावृत्यादग्नेहोश्चिद्यावारिभो वित्तरा सत् अदब्धेभिः सवितः पायुभिष्टग्ने शिवेभिरद्यपरिवाहिनो गयम् इरङ्गजिह्पः सुविता जनव्यासे रक्षामाकिर्नो अघसग्ने सयीसता प्रवीरया शुचायो रद्रिरेवामद्धर्युभिर्मधुमन्तः सुतासाः महावायो नियुतो याह्यच्छापि वा सुतस्यान्धसोमदाय गाववुपावतावतम् महीयज्ञस्य रप्सुदा उभाकन्ना हिरण्यया काव्ययो राजाने शुक्रत्वा दक्षस्य दुरोणे त्रिसादसा सधस्था दीव्या अध्वर्यो आगतज्ञरथेन सूर्यत्वचा मध्वा यज्ञसमञ्जाथे तम् प्रत्नथायम् वेनश्चोदयत् तिरश्चिनो वितातो रश्मिरेषामधस्मिदासीत् उपरिस्मिदासीत् रेतोधा आसन्महिमान आसन् स्वधा अवस्तात् प्रयातिः परस्तात् आरोदासी अपृणदा स्वर्महज्जातं यदेनमपसो अधा आरयन् सोऽध्वराय परिणीयते कविरत्यो न वाजसात ये च नोहितः उक्षेपवृत्रहन्त मायामन्दाना चिदा गिरा आङ्घूषैराविवासतः उपानः सूनवो गिरः शृण्वन्त्वमृतस्य ये स्मृळीका भावन्तु नः ब्रह्माणि मे मतयः सज्ञसुता सस्युष्मायर्ति प्रभृतो मे अद्रीः आसासते प्रतिहर्यम् चुक्थे मा हरीमहतस्तानो अच्छा अनुत्तमा ते मघवन्न किन्नुनत्वा वाऊ अस्ति देवता विदानः न जायमानो न स तेन जातो यानी करिष्या कृणुहि प्रावृद्धा तदिदा आस भुवानेषु ज्येष्ठम् यतो जज्ञ उग्रस्त्वेष नृम्नः सद्यो जज्ञानो निरीणाति शत्रो ननुयम् विश्वे मदन्त्यो मा आह
इमा उत्त्वा पुरुवसो गिरो वर्धन्तु या मम पावकवर्णास्तु च यो विपश्चितोऽभिस्तोमैरनुषत यस्यायम् विश्वार्यो दासस्येवधिपा हरिः तिरश्चीदर्येरु समेपवीरविचुभ्येत्सो अज्यते रयिः अयज्ञसहस्रमृषीभिः सहस्कृतः समुद्रयीव पप्रथे सत्यस्वो अस्य महिमा गृणेशवो यज्ञेषु विप्रराज्ये अदब्धेभिः सवितः पायुभिष्टज्ञे शिवेभिरद्यपरीवाहिनो गयम् हिरण्यजिह्वस्सु वितायनव्यसे रक्षामा किम् नो अहसज्ञे सलीसता ॐ इति द्वात्रिंशोऽध्यायः अथ त्रयत्रिंशोऽध्यायः ॐ यज्जाग्रतो दूरमुदैति दैवम् पदो सुप्तस्य तथैवैति दूरम् गमम् ज्योतिषाम् ज्योतिरेकम् तन्मे मनः शिव सङ्कल्पमस्तु पितुर्नस्तोषम् महो धर्मानन्तवेशीम् यस्य त्रितो व्योजसा वृत्रम् विपर्वमर्दयात् अन्विदानुमते त्वम् मन्या आसी सञ्चानस्कृधि क्रत्रे दक्षायनो हि न प्रण आयोग्रशितारिषः शिनीवालिवृतुष्ठुके या देवानामसि स्वसा जुषस्वाहव्यमाहूतम् प्रजान् देविदिग्भिनः पञ्चानद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरित् त्वमग्ने प्रथमो अङ्गीरारिषिद्देवो देवानामभवः शिवस्वखा तवव्रते कवयो विद्मनापसो जायन्तमरुतो भ्राजदृष्टयः त्वन्ना अग्ने तव देवपायुभर्मघो न रक्षतम् वश्च वन्द्य त्रातातोकस्य तन ये गवामस्य निमेषज्ञ रक्षामाणस्तवव्रते उत्तानायामवाभरा चिकित्वान् सद्य प्रवीता वृषानन्दजाना अरुषस्तोपोरुसदस्य पालयिलायास्पुत्रो वयुने जनिष्ठा इलायास्त्वापदे वयन्नाभा पृथिव्या अधि जाता वेदो निधि मह्यग्ने हव्यायोर्युहवे प्रमन्महे सवसानाय सुषमाङ्गूषम् गिर्वाणसे अङ्गिरस्वत् सुवृक्तिभिस्त्वतरिग्नियायार्चा मार्कम् नरे विश्रुताय प्रवो महे महिनमो भरध्वमाङ्गूष्यज्ञ सवसानाय साम येनानः पूर्वे पितरपदज्ञार्चन्तो अङ्गीरसोगा अविन्दन् इच्छन्ति त्वा सोम्यासः सखाय शृण्वन्ति सोमम् दधाति प्रयाज्ञसि तितिक्षन्ते अभिसत्यम् जनानाविन्दत्वदा कश्चन हि प्राघेतः न ते दूरे पारमाचिद्रजाग्रस्यातु प्रयाहि हरिवो हरिभ्याम् स्थिराय वृष्णे सवाना कृते मा युक्ताग्रावानः समिधाने अग्नौ अषाल्हैयुत्सुवृताना सुपप्रिग्स्वर्षामप्साम् वृजनस्य गोपाम् भरेषु जाज्ञ सुक्षितिज्ञ सुस्रवा सञ्जयन्तम् त्वा मनोमदेम सोम सोमो अधेनज्ञ सोमो अर्वन्तमासुज्ञ सोमो अवीरम् कर्मण्यम् ददाति सादन्यम् विदध्यज्ञ सभेयम् पितृश्रवाणय्यो ददासदस्मै त्वमिमा वोषाधीः सोमविश्वास्तमपो आजनयस्त्वङ्गाः
सप्तमातादन्थोर्वन्तरिक्षन्तम् ज्योतिषावितमो अववर्थ देवेन नो मुनसा देवसोमराय भागज्ञसाहसावन्नभियुज्य मात्मादा नदीशीषे वीर्यस्योभयेभ्यः प्रचिकित्सागयष्टौ अष्टौ व्यक्यत्कपुः पृथिव्यास्त्रीधन्वयो जना सप्तसिन्धून् हिरण्याक्षः साविता देव आगाद्दधद्रत्ना दासुषेवार्याणि हिरण्यपाणिः सविता विचर्षणि रुभेद्या वा पृथिवी अन्तरीयते अपामी वां बाध देवेति सूर्यमभिकृष्णेन रजसाद्या मृणोति हिरण्यहस्तो असुरस्सु नीथस्सु मृळीकस्त्वायात्पर्वा अपसेधम् रक्षसो यातु धानानस्ताद्देवप्रातिदोषम् गृणानः एते पन्थाः सवितः पूर्व्यासो रेणवः सुकृतान्तरिक्षे ते भिन्न अद्य पथिभिः सुगेभिः रक्षासन अदि च ब्रूहि देवा उभावीवदमश्विनो भानः शर्म यच्छतम् अविद्रियाभिरूतिभिः अप्रस्वतीमस्विना वाचामस्मे कृतम् नो दशामनीषाम् अद्योत्येव से निह्वायेवाम् मृदे च नो भवतम् वाच सातौ द्युभिरक्तृभिः परिपातमस्मानरिष्टेभिरश्विना सौभागेभिः तन्नो मित्रो वरुणो मामहन्तामदि दुःसिन्धुपृथिवी उदत्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतम् मत्यम् च हिरण्ययेन सवितारथेन देवो यातिभुवनानि पश्यन् आरात्रिवार्थिवग्रजः पितुरः प्रायुधामभिः दिवः सदाग्नेऽसि बृहति वितिष्ठ स आत्वेषम् वर्तते तमाः उषस्तच्चित्रमाभालास्मभ्यम् वाजिनीवति येन तोकम् च तनयम् च धामहे प्रातर्जितम् वगामुग्रज्ञहूवेम वयम् पुत्रमदीतेर्यो विधर्ता आर्द्रच्छिद्यम् मन्यमानस्तुरच्छिद्राजाच्छिद्यम् वगम् भक्षीत्याः पूषन्तव व्रते वयन्नरिष्येम कदाचन स्तोतारस्त इहस्मासि पथस्पाथः परीपतिम् वचस्या कामेन कृतो अभ्याणलर्कम् स नो रासच्छुरुदश्चन्द्राग्राधियन्धियज्ञेशीषधाति प्रपूषा त्रीणि पदा विचक्रमे विष्णुर्गोपालाभ्यः अतो धर्माणि धारयन् तद्विप्रासो विपन्यवो जागृवाग्स समिन्धते विष्णोर्यत्पारमम् पदम् घृतवाती भुवानामभिश्रियोर्विपृथिवा दुदुघे सुते सहसा जावा पृथिवी वरुणस्य धर्माणा विष्काभिते अजरे भूरिरेतसा येन सपत्ना अपते भवन्तिन्द्राग्निभ्यामवाबाधामहेतान् मसावो रुद्रा आदित्या उपरि स्पृशम् मोग्रम् चेत्तारमधिराजमक्रम् आनासत्या त्रिभिरेकादशैरिह देवेभिर्यातुम् मधुपेयमस्विना प्रायुस्तारिष्टन्नीरपाग्सि वृक्षतग्सेधातम् देशो भवतग्स चाभुवा एष वस्तो मामरुत इयङ्गीयन्मान्दार्यस्य मान्यस्य कारोः एषा यासियोष्टतन्वे वयाम् विद्यामेषम् मृगम् जीरदानु सहस्तो वाः सह छन्दस आवृतः सह प्रामारुषयः सप्तदैव्याः
पूर्वे एषाम् पन्थामनुदिश्य धीरा अन्वालेभिरे रुच्छो नरस्मीन् आयुष्यम् वर्चस्य गैरायस्पोषमोद्धीतम् इदग्गहिरण्यम् वर्चस्वद्वेत्रायावीसता दुमाम् न तद्रक्षाग्नेऽसि न पि सा चास्तारन्ति देवानामोजः प्रथमजग्ः केतत् यो बिभर्तीदाक्षायणग्नहिरण्यज्ञ स देवेषु कृणुते दीर्घमायुः स मानुष्येषु कृणुते दीर्घमायुः यदा बध्नन्दाक्षायणाहिरण्यज्ञ सतानीकाय सुमनस्य मानाः तन्न आबध्नामि सतसारदायायुष्माञ्जरदष्ट्यर्यथा सम् उत नो हिर्बुद्ध्यशृणात्वजयेकापा पृथिवी सा मुद्रः विश्वे देवारुतावृधो हुवानास्तुता मन्त्राः कविसस्तावन्तु इमा गिरा आदित्येभ्यो घृतस्मोः सनाद्राजभ्यो जुह्वा आजुहोमि शृणोतु मित्रो अर्यमा भवो नस्तु विजातो वरुणो दक्षो अग्निसाः सप्तर्षाय प्रतीहिताः शरीरे सप्त रक्षन्ति सदमप्रामादम् सप्तापस्वपातो लोकमीयुस्तत्र जागृतो अस्वप्नजौ सत्रसदौ च देवौ उत्तिष्ठ ब्रह्मणस्पते देवयन्तस्त्वे महे उपप्रयम् पुमरुतः सुदान वयुन्द्रप्रासूर्भावास च प्रणूनम् ब्रह्मणस्पतिम् मन्त्रम् वदत्युच्यम् यस्मिन्निन्द्रो वरुणो मित्रो अर्यमा देवा भोकाग्नेऽसि चक्रिरे ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनायम् च जिन्वा विश्वम् तद्भद्रम् यदवन्ति देवा बृहद्वादेन विदथे सुवीराः इमा विश्वा विश्वकर्म वायो नः पितान्न पतेन्नस्य नो देहि ॐ इति त्रयत्रिंशोऽध्यायः अथ चतुस्त्रिंशोऽध्यायः ॐ देवसवितः प्रसूवयज्ञम् प्रसूवयज्ञपातिम् भगाय दिव्यो गन्धर्वः केतपोः केतम् नः पुनातु वाचस्पतिर्वाचम् न स्वदतु तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् विश्वानि देवसवितद्दुरितानि परा आसु वा यद्भद्रम् तन्न आसु वा विभक्तारग्हवामहे वसोऽश्चित्रस्य राधसः सवितारम् द्विचक्षसम् ब्रह्माणे ब्राह्मणम् क्षत्राय राजन्यम् वरुद्ध्यो वैश्यम् तपासे शूद्रम् तमासे तस्कारम् नारकाय वीरहनम् स्वात्मने क्लीबमाक्रयाय अयोगूम् कामाय बुग्गश्च लोमतिकृष्टाय मागधम् वृत्ताय सूतम् गीताय शैलोषम् धर्माय सभाचरन् नरिष्ठायै विमलम् धर्माय रेभग्हसाय कारीमानन्दाय स्त्रीशखम् प्रमदे कुमारी पुत्रम् मेधायै रथकारम् धैर्याय तक्षानम् प्रवासे कौलालम् मायायै कर्मारग्रूपाय मणिकारग् शुभे वपग् सारव्यायायुषुकारग् हेत्यैधानुष्कारम् कर्मणेज्याकारम् ज्येष्ठाय रज्जुसर्जम् मृत्यवे मृगयुमन्ताकायस्वनिनम् नदेभ्यः पौञ्ज्येष्ठमृक्षीकाभ्यो नैषादम् पुरुषौ व्याघ्राय दुर्मदम् गन्धर्वाप्सरोभ्यो
व्रात्यम् प्रयुभ्यवुन्मत्तग्सत्पदेव जनेभ्यो प्रातिपदमये अभ्यक्कितवमीर्यता आया अकीतवम् पिशाचेभ्यो विदलकारीया तुधाने अभ्यक्कण्टकीकारीम् सन्धये जालङ्गेघायोपपतिमात्यै परिवित्तम् निरृत्यै परिविविदानमराध्यायेदि सुपतिम् निष्कृत्यैवे संस्कारीज्ञ संज्ञानाय स्मरकारीम् प्रकामोद्यायोपसदम् वर्णायानुरुदम् बलायोपदा उत्सारेभ्यः कुब्जम् प्रमुदे वामनम् द्वाद्भ्यस्वामग्रस्वप्नायान्धमधम् मायवधिरम् पवित्राय विषजम् प्रज्ञानाय नक्षत्रदर्शमा शिक्षायैय प्रश्निनामुपशिक्षाया अभिप्रश्निनम् मर्यादायैय प्रश्नविवाकम् अन्वेभ्यो हस्ति पञ्चवाया स्वपम् पुष्ट्यै गोपालम् वीर्याया विपालम् तेजसेजपालमिरायै कीनासम् कीलालाय सुरागारम् भद्राय गृहपग्श्रेयसे वित्तधमाध्यक्षायानुक्षत्रारम् ीदार्वाहारम् प्रभायाग्नेदम् रत्नस्य विष्टपायाभिषेक्तारम् वरिशिष्टाय नाकाय परिवेष्टारम् देवलोकाय प्रेषितारम् मनुष्यलोकाय प्रकरितारज्ञे सर्वेभ्यो लोकेभ्यामुपसेक्तारमवारित्यै धाय अपमन्थितारम् मेधाय वासपल्कूलीम् प्रकामाय रजयित्रीम् हृदयेऽस्तेन हृदयम् वैराहत्यायपि शूनम् विविक्तेय क्षत्तारमोपद्रष्ट्यायानुक्षत्तारम् बलायानुचरम् भूम्ने पारिष्कन्दम् प्रियाय प्रियवादिनमरिष्ट्यास्वसादग्गः स्वर्गाय लोकाय वागदुगम् वरिष्ठाय नाकाय परिभेष्टारम् मन्यवेयस्तापम् क्रोधाय निसरंयोगाय योक्तारग्रेशोकायाभिसत्तारम् क्षेमाय विभोक्तारमुत्कूलनिकूलेभ्यस्तृष्टिनम् बपूषेमानस्कृतज्ञशीलायाञ्जनीकारीन् निर्वृत्ते कोशकारी यमायासू यमायमसुमथर्वभ्यो वातोकाग्रसंवत्सराय पर्यायिनीम् परिवत्सराया बीजातामिदावत्सरायातीर्त्वारीमिद्वत्सरायातिष्कद्वारीम् वत्सराय विजज्जराग्रसंवत्सराय पलिग्नी मृगुभ्यो आदिनसन्दग्रसाद्येभ्यश्चर्मम्नम् सरोभ्यो दैवरमुपस्तावाराभ्यो दासम् वै सन्ताभ्यो वैन्दन्नड्बलाभ्यः सौष्कालम् पाराय माग्रारमवाराय केवर्तम् तीर्थेभ्य आन्दम् विशामेभ्यो मैनालम् स्वनेभ्यः पर्णगङ्गुहाभ्यः किरातग्रेशानभ्यो जम्भाकम् पर्वतेभ्यः किम् पौरुषम् बीभत्सायै पौल्कसंवर्णाय हिरण्यकारम् तुलायै वाणिजम् पश्चादोषाय ग्लाविनम् विश्वेभ्यो भूतेभ्यस्विद्मलम् भूत्यै जागरणमभूत्यै स्वपनमार्त्यै जनवादिनम् वृद्ध्या अपकल्पग्सग्सराय प्रच्छिदम् अक्षराजाय कितवम् कृताय आदिनवदर्शम् त्रेतायै कल्पिनम् द्वापरायाधिकल्पिनामास्कन्दाय सभास्थानम् मृत्यवे गो यच्छमन्ताकाय गोघातम् श्रुते योगाम् विकृन्तन्तम् भिक्षामानमुपतिष्ठाति दुष्कृताय चराकाचार्यम् पाप्मने शैलगम्
प्रतिश्रुत्काय अर्तनं घोषाय भषमन्ताय बहुवादिनामनन्ताय मूकग्शब्दायालम्बराघातम् महासेवीना वादं क्रोशाय तूलवध्वमावरस्पराय शङ्खध्वं वनाय वनपमन्यतो अरण्याय दावपम् नर्माय पुग्गश्चलोग्रहसाय कारीयादशेषा बल्याङ्गामन्यङ्गनकमभिक्रोशकन्तान् महसे वीणावादम् पा निघ्नन्तो न बध्वन्तान् नृत्ताय आनन्दाय तलवम् अग्नयेऽपीवानम् पृथिव्यीपीठसत्विनम् वायवे चाण्डालमन्तरिक्षाय वग्सनत्तिनम् दिवे खलतिग्रे सूर्याय हर्यक्षम् नक्षत्रेभ्यक्यन्विरम् चन्द्रमासे किला समह्ने शुक्लम् पिङ्गाक्षग्रात्री कृष्णम् पिङ्गाक्षम् अथैतानष्टौ विरूपानालभतेति शुक्लम् चाति कृष्णम् चाति दीर्घम् चाति ह्रस्वम् च अतिस्थूलम् चाति कृशम् चाति कूल्बम् चाति लोमसम् च शूद्रा ब्राह्मणास्ते प्राजापत्याः मागधः पुग्रश्चले क्लीवक्कीतवो शूद्रा अब्राह्मणास्ते प्राजापत्याः ॐ इति चतुस्त्रिंशोऽध्यायः।